तत्र तत्र स्वस्वत्व निवृत्तिपूर्वक परस्वत्वापादनं कुत्र भवति? गवि भवति। एवञ्च गवाभिन्न आश्रयनिष्ठा यथा वा तत्र तण्डुल अभिन्न आश्रयनिष्ठा विक्लृत्य अनुकूलः इति उक्तं तद्वत् गवाभिन्न आश्रयनिष्ठ स्वस्वत्वापादन स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वापादनानुकूलः वर्तमानकालिकः व्यापारः। तदनन्तरं देवदत्तः विप्रायगां ददाति। अतः एकत्वविशिष्ट देवदत्त अभिन्न आश्रयनिष्ठः व्यापारः सर्वमागतं वा? तदनन्तरं सर्वं वदामः। तच व्यापारः हस्तकरणकः विप्रसम्प्रदानकः मार्ग अथवा मठकर्मकः मठ अधिकरणकः कर्ता उक्तः कर्म उक्तं करणमुक्तं सम्प्रदानमुक्तं गृह अपादानकः गृहात् आदाय किल अतः गृह अपादानकः। तदनन्तरं मठ अधिकरणकः। यदि विप्राय देवदत्तः विप्राय स्वस्य गां ददाति इति यदि वदामः तदानीं स्वसम्बद्ध तत्र कथं वक्तव्यं? तत्र गवाभिन्न आश्रयनिष्ठ स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वापादनानुकूलः इति उक्तं किल। तत्र गवाभिन्न इत्यत्र गोविशेषणत्वेन स्वसम्बद्ध षष्ट्याः सम्बन्धः अर्थः किल। स्वसम्बद्ध गवाभिन्न आश्रयनिष्ठ स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वापादनानुकूलः इति वक्तव्यम्। परन्तु एतस्य षष्ठ्यन्तस्य तत्रैव प्रयोगः इति न, सर्वत्रापि षष्ठी प्रयोक्तुम् अर्हा एव। कथं? देवदत्तः स्वस्य कराभ्याम् इति वदति। तत्र करकरणकः इति वदामः किल, तत्र स्वसम्बद्धकरकरणकः स्वस्य करेण। तदनन्तरं स्वस्य गृहात् स्वसम्बद्ध गृह अपादानकः स्वस्य पुत्राय यदि वदामः स्वस्य छात्राय पुत्राय इति मास्तु स्वस्य छात्राय तथा स्वस्य मार्गे इत्युक्ते एतादृश षष्ठ्यन्तस्य सर्वैः अपि विभक्त्यन्तैः सह अन्वयः भवति। एवं रीत्या अन्वयः ज्ञातं वा? सर्वम् अन्ते स्पष्टीक्रियते। इदानीं फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति पाठितं। धातुः इत्यत्र स्मृतः इति वचनविपरिणामेन अन्वयः व्याख्यानं। फलव्यापारयोर्धातुः आश्रये तु तिङः स्मृताः इति विद्यते किल। आश्रये अर्थे तिङः स्मृताः आश्रये अर्थे तिङः स्मृताः आश्रये वाच्ये तिङः वाचकाः स्मृताः। कथं? सत्यं। तर्हि फलव्यापारयोः वाच्ययोः धातुः वाचकः स्मृतः इति एकवचनं किल तत्र स्यात्। स्मृताः इति बहुवचनं प्रयुक्तं किल त्वया। अतः इयं कारिका न साधुः ज्ञायते वा। फलव्यापारयोः वाच्ययोः धातुः वाचकः स्मृतः इति किल स्यात्। कथं वा स्मृताः इति प्रयुक्तं? प्राथम्यात् स्मृतः इत्येव किल प्रयोक्तव्यं। फलव्यापारयोर्धातुः स्मृतः आश्रये तु तिङः स्मृताः। तर्हि प्राथम्यात् एकवचनं किल प्रयोक्तव्यम् इत्युक्ते धातुः इत्यत्र यदा अन्वयः तदानीं स्मृताः इति पदं स्मृतः इति
एकवचनान्ततया विपरिणमय्य अन्वयः करणीयः वचनविपरिणामेन अन्वयः फलं फलम् इत्युक्ते पच् धातुविषये फलं किं रूपं विक्लित्यादि एवं च पश्य सर्वस्यापि धातोः फलं फलम् इति सामान्यं किञ्चित् न अर्थः तत्र फलविशेषः एव वाच्यः ज्ञायते वा पच् धातुः तदानीं फलविशेषः एव अर्थः विक्लित्तिरूपफलविशेषः दा धातुः स्वस्वत्वनिवृत्तिपूर्वकपरस्वत्वापादनरूपफलविशेषः एव अर्थः फलं फलम् इति सामान्य अर्थः न इति फलं फलम् इति सामान्यमेव वाच्यं तदानीं सर्वेषामपि धातूनां भेदः एव न स्यात् पठ् पच् इत्युक्ते सर्वमपि कथं प्रतीयेत पठति इत्युक्ते अपि अर्थप्रतीतिः समानः एव स्यात् पचति इत्युक्ते अपि अर्थप्रतीतिः समानः यतः सर्वस्यापि कः अर्थः फलं फलमेव अर्थः यथा वा अस्माकं छात्राः सर्वासु अपि कक्ष्यासु समानतया व्यवहरन्ति मुखभावः समानः एव श्रीरामतुल्याः एते वनं गच्छ इत्युक्ते अपि मुखं समानमेव राज्यं स्वीकुरु इत्युक्ते अपि तस्य मुखं तथैव आसीत् इति वर्णयति तद्वत् अस्माकं छात्राः तद्वत् स्यात् पठति इत्युक्ते पठति इत्युक्ते अपि तथा मास्तु इति विचिन्त्य अयं भेदः विद्यते फलं विक्लित्यादि व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया व्यापारः इत्युक्ते व्याकरणैः व्यापारः इति यः कोऽपि पदार्थः उच्यते परन्तु मीमांसकैः भावना इति अन्यः पदार्थः उच्यते एवं न चिन्तनीयम् अयमेव व्यापारः भावना इति उच्यते अयमेव व्यापारः क्रिया इति उच्यते अस्य एव साध्यक्रिया क्रिया तत्र द्विविधा सिद्धक्रिया साध्यक्रिया इति क्रिया द्विविधा इति वक्ष्यते तत्र तिङन्तविषये क्रिया किं रूपा भवति साध्यक्रियारूपा भवति तिङन्तविषये पचति इति वदामि तिङन्तं तत्र पच् धातोः यः व्यापाररूपः अर्थः सः व्यापारः साध्यव्यापारः सा क्रिया साध्यक्रिया सा भावना साध्यभावना पाचकः इति वदामः अथवा पचनं मधुरम् इति वदति तत्रापि पच् धातुः विद्यते परन्तु तत्र तिङ् नास्ति आख्यातं नास्ति तत्रापि पच् धातोः व्यापारः अर्थः स तु व्यापारः सिद्धरूपः स च व्यापारः सिद्धरूपः तर्हि पचनम् इत्यत्र पच् धातोः व्यापारः सिद्धव्यापारः सिद्धक्रिया सिद्धभावना कति अर्थाः असत् नम्बुदाण्ड क्रिया इत्युक्ते व्यापारः इत्युक्ते भावना इत्युक्ते अपि समानः एव किल मूणु तडவை என்ன மூணுன்றியா இப்படிலாம் வளராதடா புத்தி வளராத அப்புறமா அதுக்கு உனக்காக தான் எண்ணி பார்த்தேன் நான் நாலுன்னு சொல்லாமல் இருந்திய व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया उक्तं च इदानीं सिद्धं नाम किं साध्यं नाम किम् इति निरूप्यते अनन्तरं पश्यामः